हरिः ओ नमामि दूतं रामस्य सुखदं च सुरध्रुवं पीनरुत्तमहाभाहुं सर्वशत्रुनिवारणम् नानारत्नसमायुक्तं कुण्डलादिविराजितं सर्वदाभीष्टदातारं सतां वै दृढमाहमे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चकाद्यैश्च शक्तितः व्रजामिषी हेनकांतिसमप्रभं हेन कान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारय पटे नित्यं स्तोत्रं भक्ताद्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रान् यशोर्थी लभते यशः विद्यार्थी लभते धनार्थी विद्या, लभते धनम् सर्वथा मास्तु सन्देहो हरिः साक्षि जगत्पति यः करोत्यत्र सन्देहम् स नरकम् ध्रुवम् इति श्रीव्यासराजविरचितं यन्त्रोद्धारक श्रीहनुमत्स्तोत्रं सम्पूर्णम्